भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्रीमद्भागवते द्वादश स्कन्धे अथ चतुर्थो अध्यायः। श्रीशुक उवाच। कालस्ते परमाण्ड्वादिर्द्विपरार्धावधिर्नृप कथितो युगमानं च शृणु कल्पलयावपि चतुर्युगसहस्रं च ब्रह्मणो दिनमुच्यते सकल्पो यत्र मनवश् चतुर्दश विशाम्पते तदन्ते प्रलयस्तावान् ब्राह्मी रात्रिरुदाहृता त्रयो लोका इमे तत्र कल्पन्ते प्रलयाय हि एष नैमित्तिकः प्रोक्तः प्रलयो यत्र विश्वशृक् सेतेनन्ताशनो विश्वम् आत्मसात्कृत्य चात्मभूः द्विपरार्धे त्वतिक्रान्ते ब्रह्मणः परमेष्ठिनः तदा प्रकृतयः सप्त कल्पन्ते प्रलयाय वै एष प्राकृतिको राजन् प्रलयो यत्र लीयते आण्डकोशस्तु संघातो विघात उपसादिते पर्जन्यः शतवर्षाणि भूमौ राजन्न वर्षति तदा निरन्ये ह्यन्योन्यं भक्षमाणाः क्षुधार्तिता क्षयं यास्यन्ति शनकैः कालेनोपद्रुताः प्रजाः सामुद्रं दैहिकं भौमं रसं सांवर्तको रविः रश्मिभिः पिबते घोरैः सर्वं नैव विमुञ्चति ततः संवर्तको वह्निः संकर्षणमुखोत्थितः दहत्यनिलवेगोत्थः शून्यान् भुवि वरानथ उपर्यधः समन्ताच्च शिखाभिर्वह्नि सूर्ययोः दह्यमानं विभात्यण्डं दग्धगोमय पिण्डवत् ततः प्रचण्डपवनो वर्षाणामधिकं शतं परः सांवर्तको वाति धूम्रं खं रजसावृतं ततो मेघकुलान्यङ्ग चित्रवर्णान्यनेकशः शतं वर्षाणि वर्षन्ति नदन्ति रभसस्वनैः तत एकोदकं विश्वं ब्रह्माण्डविवरान्तरं तदा भूमेर्गन्धगुणं ग्रसन्त्याप उदप्लवे ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते अपां रसमथो तेजस् तालीयन्तेऽथ नीरसाः ग्रसते तेजसो रूपं वायुस्तद्रहितं तदा लीयते चानिले तेजो वायोः खं ग्रसते गुणं स वै विशति खं राजन् ततश्च नभसो गुणं शब्दं ग्रसति भूतादिर्नभस्तमनुलीयते तैजसश्चेन्द्रियाण्यङ्ग देवान् वैकारिको गुणैः महान् ग्रसत्यहङ्कारं गुणाः सत्त्वादयश्च तं ग्रसते व्याकृतं राजन् गुणान् कालेन चोदितं न तस्य कालावयवैः परिणामादयो गुणाः अनाद्यनन्तम् अव्यक्तं नित्यं कारणमव्ययं न यत्र वाचो न मनो न सत्त्वं तमो रजो वा महदादयो यमी न प्राणबुद्धीन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः न स्वप्नजाग्रन्न च तत्सुषुप्ति
सुप्तं नखं जलं भूरिनिलोग्निरर्कः संसुप्तवच्छून्यवद प्रतर्क्यं तन्मूलभूतं पदमामनन्ति लयः प्राकृतिको ह्येष पुरुषाव्यक्तयोर्यदा शक्तयः सम्प्रलीयन्ते विवशाः कालविद्रुताः बद्धीन्द्रियार्थरूपेण ज्ञानं भाति तदाश्रयम् दृश्यत्वाव्यतिरेकाभ्याम् आद्यन्तवद्वस्तु यत् दीपश्चक्षुश्च रूपं च ज्योतिषो न पृथग् भवेत् एवं धीः खानिमात्राश्च न स्युरन्यतमादृतात् बुद्धेर्जागरणं स्वप्नः सुषुप्तिरिति चोच्यते मायामात्रमिदं राजन् नानात्वं प्रत्यगात्मनि यथा जलधरा व्योम्नि भवन्ति न भवन्ति च ब्रह्मणीदं तथा विश्वं वयव्युदयाप्ययात् सत्यं ह्यवैवः प्रोक्तः सर्वावयविनामिह विनार्थेन प्रतीयेरन् पटश्येवाङ्गतन्तवः यत् सामान्यविशेषाभ्याम् उपलभ्येत सा भ्रमः अन्योन्यापाश्रयात् सर्वम् आद्यन्तवद्वस्तु यत् विकारः ख्यायमानोऽपि प्रत्यगात्मानमन्तरा न निरूप्योऽस्त्यणुरूपी स्याच्चेच्चित्सम् आत्मवत् नहि सत्यस्य नानात्वं विद्वान् यदि मन्यते नानात्वं छिद्रयोर्यद्वद् ज्योतिषोर्वातयोरिव यथा हिरण्यं बहुधा समीयते नृभिः क्रियाभिर्व्यवहारवर्त्मसु एवं वचोभिर्भगवान् धोक्षजो व्याख्यायते लौकिकवैदिकैर्जनैः यथा घनोर्क प्रभवोर्कदर्शितो ह्यर्काशभूतस्य च चक्षुषस्तमः एवं त्वहं ब्रह्मगुणस्तदीक्षितो ब्रह्माशकस्यात्मन् आत्मबन्धनः घनो यदार्क प्रभवो विदीर्यते चक्षुः स्वरूपं रविमीक्षिते तदा यदा ह्यहङ्कार उपाधिरात्मनो जिज्ञासया नश्यति तर्हि अनुस्मरेत् यदैवमेतेन विवेकहेतिना मायामयाहङ्कारणात्मबन्धनं चित्वाच्युतात्मानुभवोऽवतिष्ठते तमाहुरात्यन्तिकमङ्गसंप्लवम् नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तप उत्पत्तिप्रलयावेके सूक्ष्मज्ञाः सम्प्रचक्षते कालस्रोतोजवेनासु ह्रियमाणस्य नित्यदा परिणामिनामवस्थास्ता जन्मप्रलयहेतवः अनाद्यन्तवतानेन कालेनेश्वरमूर्तिना अवस्थानैव दृश्यन्ते वियति ज्योतिषामिव नित्यो नैमित्तिकश्चैव तथा प्राकृतिको लयः आत्यन्तिकश्च कथितः कालस्य गतिरीदृशी एताः कुरुश्रेष्ठ जगद्विधातुर्नारायणस्याखिलसत्त्वधाम्नः लीलाकथास्ते कथिताः समाश्रिताः कार्त्स्येन नाजोऽप्यभिधातुमीशः संसारसिन्धुमतिदुस्तरमुत्तितीर्षो नान्यः प्लवो भगवतः पुरुषोत्तमस्य
संसार सिन्धुमति दुस्तर मुत्तितीर्षोर् नान्यः प्लवो भगवतः पुरुषोत्तमस्य लीलाकथारसनिसेवण मन्तरेण पुंसो भवेद् विविध दुःखदवार्दितस्य पुराणसंहितामेता मृषिर्नारायणो व्ययः नारदाय पुरा प्राह कृष्णद्वैपायनाय सः स वै मह्यं महाराज भगवान् बादरायणः इमां भागवतीं प्रीतः संहितां वेदसंहिताम् एतां वक्ष्यत्यसौ सूत ऋषिभ्यो नैमिषालये दीर्घसत्रे कुरुश्रेष्ठ सम्पृष्टः शौनकादिभिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे 4थो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 5मो अध्यायः। श्री शुक उवाच अत्रानुवर्ण्यते भीक्ष्णं विश्वात्मा भगवान् हरिः यस्य प्रसादजो ब्रह्मा रुद्रः क्रोधसमुद्भवः त्वं तु राजन्मरिष्येति पशुबुद्धिमिमां जहि न जातः प्राग्भूतोऽद्य देहवत्त्वं न नङ्क्ष्यसि न भविष्यसि भूत्वा त्वं पुत्रपौत्रादिरूपवान् वीराङ्कुर्वद् देहादेव्य अतिरिक्तो यथा नलः स्वप्ने यथा शिरश्छेदं पञ्चत्वाद्यात्मनः स्वयं यस्मात् पश्यति देहस्य तत् आत्मा ह्यजोमरः घटे बिन्धे यथा आकाशः स्याद् यथा पुरा एवं देहे मृते जीवो ब्रह्म सम्पद्यते पुनः मनः सृजति वै देहान् गुणान् कर्माणि चात्मनः तन्मनः सृजते माया ततो जीवस्य संसृतिः स्नेहाधिष्ठानवर्त्य अग्निसंयोगो यावदीयते ततो दीपस्य दीपत्वम् एवं देहे कृतो भवः रजः सत्त्वतमो वृत्त्या जायतेऽथ विनश्यति न तत्रात्मा स्वयं ज्योतिर्यो व्यक्ताव्यक्तयोः परः आकाश चाधारो ध्रुवोऽनन्तोपमस्ततः एवमात्मानमात्मस्थम् आत्मनेवामृषप्रभो बुद्ध्यानुमानगर्भिण्या वासुदेवानुचिन्तया चोदितो विप्रवाक्येन न त्वां धक्ष्यति तक्षकः मृत्यवो नोपधिक्ष्यन्ति मृत्यूनां मृत्युमीश्वरम् अहं ब्रह्म परं धाम ब्रह्माहं परमं पदम् एवं समीक्षन्नात्मान् नमात्मन्याधाय निष्कले दशन्तं तक्षकं पादे लेलिहानं विषाननैः न द्रक्ष्यसि शरीरं च विश्वं च पृथगात्मनः एतत्ते कथितं तात यथात्मा पृष्टवान् नृप हरिर्विश्वात्मनश्चेष्टां किं भूयः श्रोतुमिच्छसि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे ब्रह्मोपदेशो नाम 5मो अध्यायः। बोलो वृंदावन बिहारी लाल की जय। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्।